ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ತುಂಬಾ ಜನರಿಗೆ ಈ ಮಂತ್ರದಿಂದ ವಿಜಯ ಅಥವಾ ಜಯ ಅಥವಾ ಗೆಲುವು ಸಿಕ್ಕಿದೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಅಖಂಡ ವಿಜಯಿ ದತ್ತ ಮಂತ್ರ ಅಂತ. ಈ ಮಂತ್ರವನ್ನು ಸಿದ್ಧಮಂಗಳ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಈ ಮಂತ್ರ ಗೆಲುವು ಕೊಡುವ ಜೊತೆ ಮಂಗಳ ಅಂದರೆ ಜೀವನದಲ್ಲಿ ಎಲ್ಲವೂ ಶುಭ ಘಟನೆಗಳೇ ನಡೆಯುವಂತೆ ನೋಡಿಕೊಳ್ಳುತ್ತದೆ. ಜೊತೆಗೆ ನೀವು ಎಷ್ಟೇ ಕಷ್ಟಪಟ್ಟರೂ ನಿಮಗೆ ಗೆಲುವು ಸಿಗುತ್ತಿಲ್ಲದಿದ್ದರೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ ನೋಡಿ. ಈ ಮಂತ್ರವನ್ನು ಜಪಿಸುವ ಮುಂಚೆ ನಾವು ಶ್ರೀಪಾದವಲ್ಲಭರ ಬಗ್ಗೆ ತಿಳಿದುಕೊಳ್ಳೋಣ. ಶ್ರೀಪಾದವಲ್ಲಭರು ಗುರು ದತ್ತಾತ್ರೇಯ ಸಂಪ್ರದಾಯದವರು. ಶ್ರೀಪಾದವಲ್ಲಭರು ಗುರು ದತ್ತಾತ್ರೇಯರ ಅವತಾರ. ಕಲಿಯುಗದಲ್ಲಿ ಗುರು ದತ್ತಾತ್ರೇಯರ ಪೂರ್ಣಾವತಾರವೇ ಶ್ರೀಪಾದವಲ್ಲಭರು. ಶ್ರೀಪಾದವಲ್ಲಭರು ಗುರು ದತ್ತಾತ್ರೇಯರ ಮೊದಲ ಅವತಾರವೂ ಹೌದು. ಅವರು ಜನ್ಮ ಪಡೆದದ್ದು ಆಂಧ್ರ ಪ್ರದೇಶದ ಪೀಠಪುರಂ ಅನ್ನುವ ಜಾಗದಲ್ಲಿ. ಇಲ್ಲಿ ಈಗಲೂ ಅವರ ದೇವಾಲಯವಿದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಒಂದು ಮಾಸದಲ್ಲಿ ಎಷ್ಟು ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಬರುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ 1. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗಂಗಮ್ಮ ಕರೆಕಲ್. ಗಂಗಮ್ಮ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ. ಶ್ರೀಪಾದವಲ್ಲಭದಲ್ಲಿ ವಲ್ಲಭ ಎಂದರೇನು? ಎ ದೀಪದ, ಬಿ ಭಕ್ತಿಯ, ಸಿ ಪೂಜ್ಯ, ಡಿ ಪ್ರೀತಿಯ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಅಖಂಡ ವಿಜಯಿ ದತ್ತ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಶ್ರೀಪಾದವಲ್ಲಭ ದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ ಜಯ ವಿಜಯೀ ಭವ ದಿಗ್ವಿಜಯೀ ಭವ ಶ್ರೀಮದಖಂಡ ಶ್ರೀ ವಿಜಯೀ ಭವ. ಓಂ ಶ್ರೀ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ. ಪೀಠಿಕಾಪುರ ನಿತ್ಯ ವಿಹಾರ ಮಧುಮತಿ ದತ್ತ ಮಂಗಳರೂಪ. जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुर नित्यविहारा मधुमति दत्ता मङ्गलरूपा। जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः। पीठिकापुरनित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्ड श्री विजयी भव। ॐ श्री दत्तात्रेयाय नमः।